िणामोदये नमः चरणम् पवित्रम् विततम् पुराणम् येन पोतस्तरतिस्मृतानि तेन पवित्रेण श्रुद्धो नः गुरुचरणपादपूजा शिव शिवा शम्भाराज्ञाय प्रवर्तमानस्य आद्यब्रह्मणा द्वितीयपदार्थे कल्पे वैवस्वतामन्मन्तरे कलियुगे प्रथमपादे जम्भोद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिक्भागे कर्णाटकदेशे श्रीशैलस्य पश्चिमप्रदेशे व्यवहारिका चान्द्रमानेन शालीवानशके प्रपवादिसंस्के संवत्सराणाम् मध्ये श्रीशालीवानशके पत्तम्बत् नूर नलवः क्रोधिराम संवस्तरे आषाढमाशरे शुक्रेभ्यः सर्वा एभ्यो सर्वा सर्वा एद्ध्यो, नमस्ते अस्तु रुद्ररूपेभ्यः अपरोषाय विद्महे महादेवाय धीमहे कन्या रुद्र ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपते ब्रह्मा देवो मे स्तोशिवोन्न श्रीगुरुदसवारिपाद पूजान् पूजाम् समर्पयामिहे वनस्पतिर सोपेत गन्दाढ्यादोत्तम आग्रे यत् सर्व देवानाम् దేవ ప్రత్యేద్ర విత్వాం ధూప దీప మాధ్రాప యామేహ అమింవతః ఓం నమశ్శివం అంటే ఎల్లరు కూడా ఆ వెళ్ళొడు గురువరసి పెద్ద వసవకే బయవి దూరకే పరతరా నిలిజేయ మంగళ గురువరసి పెద్ద వసవకే బయవి దూరకే పరతరా నిలిజే మాయ మోహమ ఆకైదదేవకే మాయ ನೀವಿನ್ನು ಕನ್ನಡ ನಾಡು ವಾಹಿನಿಯನ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿಕೊಂಡಿಲ್ವಾ ಈಗಲೇ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಬಲ್ ಐಕಾನ್ ಅನ್ನ ಒತ್ತಿ ನೋಟಿಫಿಕೇಶನ್ಗಳನ್ನ ಪಡೆಯಿರಿ